प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनाः न विदुः आसुराः। न शौचं न अपि च आचारः न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। जनान विदुरासुराः। न शौचं नापि चाचारो न शौचं नापि चाचारो न सत्यं तेषु विद्यते। न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः। न शौचं नापि चाचारो न सत्यं तेषु विद्यते।